दशकं 12 स्वायम्भुवो मनुरथो जनसर्गशीलो दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यव निर्निमग्ना स्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयम्भोः अम्बोरुहाक्ष तव पादयुगं व्यचिन्तीत् आहा विभो जलमहं न्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि यत्त्वं त्वदङ्घ्रियुगलं शरणं यतोऽस्य नासापुटात् समभवः शिशुकोलरूपी अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्तात् भूयोत कुम्भिसदृशः समजृम्भदास्त्वम् अभ्रे तदाविदमुदीक्ष भवन्तमुच्चैः विस्मेरतां विजरगात् सह सूनुभिः स्वैः कोसावचिन्त्य महिमा किटिरुद्दितो मे नासापुटात् किमु भवेदजितस्य माया यत्तं विचिन्तयति दातरि शैलमात्रः सद्यो भवन् किल जगर्दिजघोरघोरम् तन्ते निनादमुपकरण्य जनस्तपस्ताः सत्यस्थिता च मुनयो नुनूरभवन्तं तत्स्तोत्रहर्षुलमना परिणद्य भूयः तोयाशयं विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा पोतृक्षिप्तवालधिरवागुमुखघोरगुणः तूर्णप्रदीर्णजलदः परिगूर्णदक्षिणा स्तोत्रुन्मुनिन् शिशिरयन्नवतेरिथत्वम् स्तोत्रून्मुनीन् शिशिरयन्नवतेरिथत्वम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्तान् आकम्पयन् वसुमतीमगवेशयस्त्वं दृष्ट्वा ददैत्यहतकेन रसातलां ते संवेशितां झटिति कूटकिटिर्विभो त्वम् आपातुकान् विगणय्य सुरारिकेटान् दंष्ट्राकुरेण वसुधा मदधा सलीलम् अभ्युद्धरन्नदधरां दशनाग्रलग्न मुस्ताङ्कुराङ्कित इवादिकपीवरात्मा उद्धूतघोरसलिलाज्जलधेरुरुदञ्चन् क्रीडावराहवपुरीश्वर पाहि रोगात्।